श्री दक्षिणामूर्ति ॐ विद्यारूपिणे नमः ॐ महायोगिने नमः ॐ शुद्धज्ञानिने नमः ॐ पिनाकधृते नमः ॐ रत्नालङ्कृतसर्वाङ्गाय नमः ॐ रत्नमालिने नमः जटाधराय नमः ॐ गङ्गाधारिणे नमः ॐ अचलावासिने नमः अचला सर्वज्ञानिने नमः ॐ समाधिदृते नमः अप्रमेयाय नमः ॐ योगनिधये नमः ॐ तारकाय नमः ॐ भक्तवत्सलाय नमः ॐ ब्रह्मरूपिणे नमः ॐ जगद्व्यापिने नमः ॐ विष्णुमूर्तये नमः ॐ पुरान्तकाय नमः ॐ ऊक्षवाहाय नमः ॐ चर्मवाससे नमः पीताम्बरविभूषणाय नमः ॐ मोक्षसिद्धये नमः ॐ मोक्षदायिने नमः ॐ दानवारये नमः ॐ जगत्पतये नमः ॐ विद्याधारिणे नमः ॐ शुक्लतनवे नमः ॐ विद्यादायिने नमः ॐ गणादिपाय नमः ॐ पापापस्मृतिसंहर्त्रे नमः ॐ शशिमौळये नमः ॐ महास्वनाय नमः ॐ सामप्रियाय नमः ॐ स्वयं साधवे नमः ॐ सर्वदेवैर्नमस्कृताय नमः ॐ हस्तवह्निधराय नमः ॐ श्रीमते नमः ॐ मृगधारिणे नमः ॐ शङ्कराय नमः ॐ यज्ञनाथाय नमः ॐ क्रतुध्वंसिने नमः ॐ यज्ञभोक्त्रे नमः ॐ यमान्तकाय नमः भक्तानुग्रहमूर्तये नमः ॐ भक्तसेव्याय नमः ॐ वृषध्वजाय नमः ॐ भस्मोद्धोलितसर्वङ्गाय नमः ॐ अक्षमालाधराय नमः ॐ महते नमः ॐ त्रयीमूर्तये नमः ॐ परस्मै ब्रह्मणे नमः ॐ नागराजेरलं कृताय नमः ॐ शान्तरूपाय नमः ॐ महाज्ञानिने नमः ॐ सर्वलोकविभूषणाय नमः ॐ अर्दनारीश्वराय नमः ॐ देवाय नमः ॐ मुनिसेव्याय नमः ॐ सुरोत्तमाय नमः ॐ व्याख्यानदेवाय नमः ॐ भगवते नमः ॐ अग्निचन्द्रार्कलोचनाय नमः ॐ जगत्सृष्टे नमः ॐ जगद्गुप्त्रे नमः ॐ जगद्वंसिने नमः ॐ त्रिलोचनाय नमः ॐ जगद्गुरवे नमः ॐ महादेवाय नमः ॐ महानपरायणाय नमः ॐ जटाधारिणे नमः ॐ महावीराय नमः ॐ ज्ञानदेवैरलांकृताय नमः ॐ व्योमगङ्गाजलस्नाताय नमः ॐ सिद्धसङ्गसमर्चिताय नमः ॐ तत्त्वमूर्तये नमः ॐ महायोगिने नमः ॐ महासारस्वतप्रदाय नमः ॐ व्योममूर्तये नमः ॐ भक्तानामिष्टकामफलप्रदाय नमः ॐ वीरमूर्तये नमः ॐ विरूपिणे नमः ॐ तेजोमूर्तये नमः ॐ अनामयाय नमः ॐ वेदवेदाङ्गतत्त्वज्ञाय नमः ॐ चतुष्षष्टिकलानिधये नमः ॐ भवरोगभयध्वंसिने नमः ॐ भक्तानामभयप्रदाय नमः ॐ नीलग्रीवाय नमः ॐ ललाटाक्षाय नमः ॐ गजचर्मणे नमः ॐ ज्ञानदाय नमः ॐ अरोगिणे नमः ॐ कामदहनाय नमः ॐ तपस्विने नमः ॐ विष्णुवल्लभाय नमः ॐ ब्रह्मचारिणे नमः ॐ सन्न्यासिने नमः ॐ गृहस्थाश्रमकारणाय नमः ॐ दान्ताशमवतां श्रेष्ठाय नमः ॐ सत्त्वरूपदयानिधये नमः ॐ योगपट्टाभिरामाय नमः ॐ वीणाधारिणे नमः ॐ विचेतनाय नमः ॐ मन्त्रप्रज्ञानुगाचाराय नमः ॐ मुद्रापुस्तकधारकाय नमः ॐ रागहिक्कादिरोगाणां विनिहन्त्रे नमः ॐ सुरेश्वराय नमः इति श्री दक्षिणामूर्ति अष्टोत्तरशतनामावलिः सम्पूर्णम् ॐ ह्रीं दक्षिणामूर्तिये सर्वविद्यादत्तं कुरु कुरु स्वाहा ॐ ह्रीं दक्षिणामूर्तिये सर्वविद्या दत्तं कुरु कुरु स्वाहा ॐ ह्रीं दक्षिणामूर्ति सर्वविद्या दत्तं कुरु कुरु स्वाहा ఈ మంత్రాన్ని సూర్యోదయానికి ముందు స్నానం చేసి రోజుకి రెండు వేల ఐదు వందల సార్లు నలభై ఎనిమిది రోజులు జపించిన లేదా విన్న మంత్రసిద్ధి కలిగి విద్యావంతుడు సంపన్నుడు అవుతాడు పరీక్షలలో విజయం సాధిస్తారు నా ఈ వీడియో కనుక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి నా ఛానల్ గ్రోత్కి సపోర్ట్ చేయండి ఓం శ్రీ దక్షిణామూర్తియే నమ అని కామెంట్ చేయండి